अथ सप्तदशोऽध्यायः। दम्पती श्रीगुरुसंवादः। सिद्ध उवाच। अन्येद्युराह साध्वीशं पूर्वेद्युः कश्चनैत्यसन् तत्त्वज्ञानेन माश्वास्य भस्माक्षाञ्चतुरो ददौ। प्राह दृष्ट्वा गुरुं तीर्थैः पतिं प्रोक्ष्यानुयाहितम् इत्युक्त्वा गात्सकस्तीर्थरुद्राक्षमहिमा कियान्। श्रीगुरुरुवाच। रूपान्तरेण ते भावो मयैवाङ्गपरीक्षितः धन्यासि सुभगे साध्वितीर्थाक्षमहिमा त्वियान्। तन्माहात्म्यं कोऽत्र वक्तिभूषेशस्यामृतत्वदा नृणामेकादिवक्त्राक्ष गङ्गास्नानादिपुण्यदाः वरास्युर्धातुरत्नाढ्याः शिव एव सहस्रधृक्। नाक्षैर्विना पुण्यलब्धिः पापनाशोक्षधारणात् ईशनामाक्षभस्माढ्यो दुर्धरो मरुतामपि जपेक्षाः प्राज्यफलदा नाभस्माक्षैर्विना पशुः। दन्ताभ्राब्ध्यर्कनृपभूक्ष्मार्काष्टाशोन्मिताक्षतः कण्ठकश्रुतिदोश्चूडादृक्करोरांसि भूषयेत्। काश्मीरे भद्रसेनस्य सुतस्तन्मन्त्रिणोऽप्युभौ भूषां मत्वाश्मवत्स्वक्षान् बाल्येऽपि दधतुर्मुदा। शाक्त्यो राजाग्रहात् प्राह तद्धेतुं शृणु भूपते। नन्दिग्रामे पुरातन्वी वारमुख्येन्दुभासति गजाश्वधनदाराढ्या धर्मज्ञादानतत्परा। तन्नाट्यमण्डपे त्वेतौ साक्षौ मर्कटकुक्कुटौ। शिवोऽस्या वैश्यरूपेण पातिव्रत्यं परीक्षितुं धृत्वापकङ्कणं लिङ्गं भास्वद्वेश्याब्रवीत् सखीम्। परिपृच्छैनमर्घाच्चेद्रत्या वा दास्यतीत्यहं साध्वीत्वेन वधूर्भूत्वा रमयाम्यस्मि पद्मिनी। श्रुत्वोचे स तथा पृष्टं स्वैरिण्यां सत्यता कुतः युष्माकं कुलधर्मस्तु व्यभिचारो हि केवलम्। वेश्योवाच। न स्वैरिणीयं साध्व्येव लिङ्गं त्वत्र प्रमा खलु अहं त्र्यहं सती त्वेन भजे त्वां सर्वभावतः। वैश्य उवाच। गृहाणेदं पुष्पवन्तौ साक्षिणावत्र मे सुवत् स्ववाक्यं दृढभक्त्यैव विचारय पुनः पुनः। इत्युक्त्वा तत्करे बद्ध्वा कङ्कणं लिङ्गमर्पयत्। साध्वीत्वेनापि सा भेजे लिङ्गं संस्थाप्य मण्डपे। स लिङ्गो मण्डपो दग्धोऽग्निना कस्माद्रतिक्षणे। स कीशकुक्कुटो वैश्यो जुहावाग्नौ तनुं तदा। वेश्यापि भर्तृनाशार्ता कुलाचारविरुद्धतां मा भजेति निषिद्धापि स्वैः सिद्धानुगमे भवत्। दत्त्वा दानानि नत्वार्कं ध्यात्वेषं वह्निमा विशत्। प्रादुर्भूतस्तदात्र्यक्षः पञ्चास्यः प्राह पङ्क्तिदोः मायामुद्भाव्यते सर्वं मयेशेन परीक्षितं
वारमुख्यापि साध्वी त्वं प्रीतोऽस्मि वरयेप्सितम् जैह्योपस्थ्यं सुखं क्वापि न काङ्क्षे मे स्वकैः समं सायुज्यं तेऽर्पयेत्यूचे सा शिवोऽपि तथा करोत् तौ कीशकुक्कुटावेतौ पूर्वसंस्कारकारणात् एतौ स्तोक्षप्रियौ शैवौ मताश्मसमभूषणौ तच्छ्रुत्वा भावि मे सूनोर्मुने शंसेति पृच्छते राज्ञे तस्य मृतिर्नूनं सप्ताहादिति सोऽब्रवीत् मुहुराज्ञातिखिन्नेन प्रणतेनार्थितोऽब्रवीत् पराशर ऋषिर्माभिराजन् रुद्रोऽस्ति तारकः स्रष्ट्रा सृष्टौ जगद्वृद्ध्यै धर्माधर्मौ तयोः पती इन्द्रान्तकौ तौ स्वरधो नेतारौ धन्यपापिनाम् यमसारथयः काममुखा नानाघहेतवः तत्सारथ्याद्यमो लोकान् पापान् क्षिपति दुर्गतौ बुद्धीन्द्रियमनस्संस्था अमी कामादयो बलाः भीरून्निघ्नन्ति यमितगोहृद्धीनामगोचराः वेदान् स्रष्टा सृजत्तत्र दक्षास्योत्थयजुश्रुतेः महारुद्रोघहृल्लब्धो मुनिभिः प्रसृतस्ततः विप्रायत्र पठन्त्येतं कामाद्याः सकलानतं देशं शेकुरपि द्रष्टुं याम्यं शून्यमभूत्पुरम् यमशशंस तद्धात्रे स्वपन् तिष्ठन् व्रजन् कुधीः मत्तो भक्तिर्जपति चेत् सपापीशाधितं भृशम् तद्भिन्नाञ्जापकान् रुग्णान् मा प्रेक्ष मृतिगानपि श्रीविदारोग्यादिभाजस्त इत्याहयमं विधिः तस्मान्मृत्युञ्जयस्त्राता माभिः सद्ब्रह्मतः शिवे अतिरुद्राभिषेकात् स भवेद्भूपायुतायुरित् तच्छ्रुत्वा द्राक्षमाहूय सद्विप्रान् ऋष्यनुज्ञया राजानुष्ठानमारेभे श्रद्धा भक्त्या यथाविधि पाशदण्डधराः प्राप्ताः सप्तमेह्नियमानुगाः गूढाङ्गामूर्च्छितः पुत्रस्तदा तदुपरि द्विजैः प्रक्षिप्तरौद्राम्बुतीर्थमन्त्रिताक्षतसम्भवैः रौद्रैर्दूताः पराभूता जग्मुस्तेथोत्थितः सुतः प्रीतो राजा तदा विप्रान् भोजयित्वाभ्यतोषयत् सभां विरच्योपवेश्य स्वासने शाक्त्यमाभजत् रणद्वीणो हरिं गायन् तत्राप्तो नारदो नृपः तं प्रत्युद्गम्य सम्पूज्य लोकोदन्तमपृच्छत सप्राहात्र महामृत्युस्त्वत्पुत्रं हर्तुमागतः शिवदूतैः स दूतः स पराभूतो यमं ययौ यमोऽपि तैः सहैत्यैषान् दूतान् प्राहेश्वराज्ञया नियतं कर्तुमुद्युक्ते मयि यूयं क्व विघ्नदाः ऊचुस्तेदश्चित्रगुप्तं पृष्ट्वा स्वस्थो भवान्तक सपट्टे द्वादशाब्देऽल्पं मृत्युं तीर्त्वायुतायुरित् भविष्यतीति सम्प्रेक्ष्य भ्रान्तः शैवान् क्षमापयत्
दृष्टं मयेदं ते पुत्रस्त्रातः शाक्त्येन भूपते। इत्युक्त्वा नारदोगात्स्वराशीर्भिरभिनन्द्यतौ शाक्त्योऽप्यगात्स्वधामेयान् तीर्थाक्षमहिमा सती। सावित्र्युवाच यत्त्वदृग्गोचरा साक्षाज्जाता धन्यतमा गुरो उपादिशमनुं मे ते पादाब्जस्मृतिहेतवे। श्रीगुरुरुवाच नोपदेश्यो मनुस्त्रीणां पतिभक्तिस्तु तारक दत्तोऽप्यनुपयुक्तः स्याद्दातुर्हानिश्च शुक्रवत्। शृणु साध्विपुरा देवदैत्ययुद्धमभून्महत् काव्यो मन्त्रजपाद्वज्रिहतान् दैत्यान् अजीवयत्। गत्वेन्द्रः शरणं शम्भुं तच्छशंस शिवेन तु आनयित्वा कविर्लीढः सोऽपि मूत्राद्बहिर्गतः। दैत्यानेत्य पुनः शुक्रस्तान् मृतानप्यजीवयत्। त्रस्तस्तदेन्द्रो धीमन्नः पाहीति प्रार्थयद्गुरुं सप्राह तन्मनौ व्याजाद्भ्रंशितेवो जयो ध्रुवः। त्रिलोककण्टकोत्कर्षान्मन्त्रसारहृतिर्वरम् इत्युक्त्वा सकचं प्राह स्वसुतं गच्छ रे कविं। विद्यार्थित्वेन तं तुष्ट्वा मन्त्रसारं तिरस्कुरु। तं नत्वापि कचो गत्वा शुक्रं प्राहास्मि ते गुरो। शिष्यो मां प्रणतं शाधिपक्षित्वं मा निधामयि। एवमुक्तवतस्तस्य रूपसौन्दर्यमोहिता शुक्रं प्रियात्मजोचेमुं शिष्यत्वेनोररीकुरु। तच्छ्रुत्वोशनसासोऽपि तद्वात्सल्यादुरीकृतः। कचोऽपि सर्वभावेन शुक्रं गुरुमतोषयत्। ज्ञात्वा तच्छाठ्यमसुराः समिदर्थं गतं वनं तं जघ्नुर्देवयान्याः शुक्रं नाप्तः कुतः प्रियः। शुक्रोऽपि तं हतं ज्ञात्वा ध्यानान्मन्त्रप्रभावतः जीवयित्वा न यद्गेहं कचं हृष्टाभवत्सुता। मुहुर्दैत्या वने हत्वा हिंस्रेभ्यस्तत्फलं ददुः। तमदृष्ट्वैव शोचन्तीं कन्यामाश्वास्य भार्गवः। ज्ञात्वा तं भक्षितं हिंस्रैस्तत्कुक्षेर्मन्त्रशक्तितः। कार्त्स्न्यान्निष्कास्य कृत्वैक्यं सजीवं पूर्ववद्व्यधात्। पुनर्दैत्याः कचं हुत्वा तद्भस्ममधुयोजितं ददुःशुक्राय प्रमादात् सपपौ दैत्यवत्सलः। पुनः कन्यातिखिन्नाभूच्छुक्रो ज्ञात्वोदरस्थितं। दैत्याञ्छशाप ब्रह्मघ्नान् कन्यामाह सनाप्यते। दैत्यैः क्षिप्तः स मत्कुक्षौ तदा नयनतो हि मे। मृत्युर्भवेन्न को वेद दिव्यं मन्त्रं हि मां विना। कन्योचेतात मे मन्त्रमुपादिश च जीवय। तं त्वां यदेष्यति मृतिर्जीवयामि सुमन्त्रतः। नो चेत् प्राणां त्यजामीति निर्विण्णास्यै समोहतः। दत्त्वा मन्त्रं जपित्वा तं जीवयित्वा मृतिं ययौ। विदार्य जठरं प्राप्तं कचं दृष्ट्वा मृतं कविं।
मन्त्रेण जीवयामास तदा तेजा भवन्मनुः कृतकृत्यः कचो नत्वा गुरुं प्राह तदासुराः घ्नन्ति मां तद्गृहं यास्ये मदर्थे भवतोऽप्यकम् सोऽपि गच्छेत्यादिदेशकन्योचे मत्पतिर्भव मयैतदर्थमेव त्रिर्जीवितोऽसि मृतोऽप्यहो कच ऊचे गुरोः कन्या स्वसाम्बास्वर्पणाच्च तत् नोद्वाह्यातस्त्यजास्वर्ग्यं विरुद्धाग्रहमम्बभोः सा विद्यां विस्मरेत्येनं शशापापि सतां नृपः त्वां वरिष्यति मौर्ख्यात्ते नश्येन्मन्त्रो गुरोरिति मन्त्रो तेजास्तदैवाभूच्छुक्रो दीनत्वमापतत् स्त्रियै मन्त्रस्ततो देयः कार्यं गुर्वाज्ञया व्रतम् सावित्र्युवाच भगवन् सद्गुरो मन्त्रो यर्ह्यग्राह्यो हि योषितां तर्ह्येकं व्रतमाख्याहि तारकं ते स्मृतिप्रदम् श्रीगुरुरुवाच सुलभं तारकं साध्वि सोमवारमहाव्रतं व्रतोत्तमं सुधामेष्टदं केऽप्यस्याधिकारिणः सीमन्तिन्या यत्प्रभावान्नष्टोऽप्याप्तः पतिः शृणु प्राक्चित्रवर्मार्यावर्ते राजा शूरो वशीकृति धीरूपशीललक्ष्माढ्यां पुत्रीं लेभेजसेवया शान्त्याद्याढ्यासति भर्त्रायुताब्दं राज्यभोक्त्र्यसौ इत्यूचुर्गणकास्त्वेको बाल्ये वैधव्यमित्यपि राजा हृष्टोऽपि खिन्नो भूद्ववृधे सासितेन्दुवत् सा द्वादशाब्दिका श्रुत्वा वैधव्यं भाविदुःखिता न त्वैकदाप्तां मैत्रेयीं सा वैधव्यं स्म याचते तां सा ब्रवीत् सोमवारव्रताप्त्रातास्ति शङ्करः प्रतीन्दुवारं संसेव्यो गोहृत्कायैः सदाशिवः उपोष्य नक्तं भुक्त्वा वा भक्त्यास्मिन्नक्षणं स्वपेत् नश्येत् प्राप्तापि भीस्त्यक्ते व्रते कुप्येत शङ्करः पापक्षयोऽस्याभिषेकात् साम्राज्यं पीठपूजनात् गन्धादिदानात् सौभाग्यं सौगन्ध्यं धूपदानतः दीपात् कान्तिर्भोज्यदानात् भुक्तिस्ताम्बूलतो रमा दत्या पुमर्था ऐश्वर्यं जपात् ब्राह्मणभोजनात् सर्वतृप्तिः कोशवृद्धिर्होमाल्लभ्याखिलं स्तवात् तद्व्रतं कुर्विति प्रोक्त्वा सागात् कन्याकरोद्व्रतम् भूयाद्भाव्येषा देयेति मत्वा चन्द्राङ्गदायराट् ताम्बरायानुरूपाय नलगोत्रभुवे ददौ गजाश्वदासराष्ट्रादि दत्त्वापि स्वपुरे मुदा पुत्राभावात् स तं राजा मेने संस्थाप्य पुत्रवत् कालिन्द्यामेकदा क्रीडन् मज्जति स्म सतच्चराः पितरौ श्वशुरौ गत्वा तदूचुस्तत एत्यते अन्वेष्यापि न तं प्रापुः शोकं चक्रुस्तदाखिलाः कन्यानुगन्तुमुत्कापि शवाभावान्निवारिता
तामाश्वास्यानयद्राष्ट्रं चित्रवर्मा नृपः सुता शोकार्ताप्यकरोत्प्रेम्णा सोमवारव्रतं शुभम् पुत्रशोकाकुलं त्विन्द्रसेनं सस्त्रीकमुत्तमम् खिन्नं संस्थाप्य कारायां तद्राज्यं बुभुजे हितः तं नागिन्योऽम्बुमग्नं स्वं लोकं नीत्वामृतोपमं सर्पेशाय ददुःसर्पेट्सुधया तं व्यजीवयत् अलौकिकं पुरं नागान् दृष्ट्वा सचकितोऽभवत् वासुकिः प्राह तं कस्त्वं कस्य भक्तोऽसि मे वद चन्द्राङ्गद उवाच सच्छ्लोकनलवंशोत्थ इन्द्रसेनसुतोऽस्म्यहं चन्द्राङ्गदाभिधो राजा जामाता चित्रवर्मणः कालिन्द्यां पतितस्त्वत्र केनानीतो न वेद्मि तत् दैवाद्वो दर्शनं जातं सफलं जन्म कर्म मे सृष्ट्यादिहेतुः सर्वेशः सर्वात्मा चिन्मयोऽप्यजः कैलासे मूर्तिमद्योऽस्ति शम्भुर्नः कुलदैवतम् वासुकिरुवाच पूतोऽस्यत्र पुरे तिष्ठ भुञ्जन् भोगानमानुषान् सुधाकल्पद्रुपूर्णे रुक्षुग्भि निद्रालयोनिते चन्द्राङ्गद उवाच मां तु मत्वामृतं नद्यां पितरौ मे मरिष्यतः शोकार्तापि वधूर्वर्षे वर्तमाने विवाहिता श्रुत्वेति चेद्व्रजेत्युक्त्वा रत्नभूषामृतादिकं दत्त्वा ह्यश्वौ मनोवेगौ गमयामास तं स तु ससर्पोऽश्वमारुह्य गच्छन् प्रेक्ष्य मनोजवः कालिन्द्यां सोमवारे स्वां विरूपां महिषीं जगौ वधूः कस्यासि कन्या त्वं शोकार्तासि कुतोऽङ्गने सा तच्छ्रुत्वा सखीं प्राह कथयास्मै सविस्तरम् सख्युवाच चन्द्राङ्गदवधूश्चित्रवर्मकन्येयमत्र तु प्रियो नष्टस्तच्छुगार्ता स्नात्यत्राद्यास्ति सद्व्रतम् कारायां श्वशुरावस्याः संस्थाप्य बुभुजे स्वयं राज्यं रिपुः सोमवारव्रतमेषा करोत्यतः सीमन्तिन्यपि तद्रूपं दृष्ट्वा स्वपतिसन्निभः कोऽयं धूर्तोऽस्ति यक्षो वा भाति वा स्वप्नहृद्भ्रमः इति मत्वा शुशोचैनामाश्वास्याहैष्यतित्र्यहात् पुण्याद्भर्ता तवेत्युक्त्वा राष्ट्रं चन्द्राङ्गदो ययौ सापि तूष्णीं ययौ राष्ट्रं पितुश्चन्द्राङ्गदस्त्वरिं स्वागमं श्रावयामास सभीतो मुक्तवान् नृपम् द्विषाक्षमापितो मुक्तश्चन्द्रसेनः समागतं श्रुत्वा नष्टं सुतं वद्ध्वा प्रेमाश्रुतोऽभवत्क्षणात् अलङ्कृतं पुरं सोऽपि प्रविश्य पितरौ दृढं समालिङ्ग्यादितः सर्वं शशंस पुलकाङ्कितः सर्पं सत्कृत्य राज्याय प्रेरयत्पितृनुज्ञया गत्वा श्वशुरराष्ट्रं स्वभार्या शोकं जहारसः आनीतानर्घवस्तूनि तस्यै दत्त्वा तया सह राज्यमेत्याभिषिक्तः स जिष्णुवद्बुभुजे श्रियम् इयान् व्रतप्रभावस्तद्व्रतं कुर्वित्यजोब्रवीत्
ततः प्रभृत्युभौ भक्त्या चेरतुर्व्रतमुत्तमं गुर्वाज्ञयेयितुर्गेहं प्रत्यब्दं गुरुदर्शनं कृत्वा श्रीपुत्रपौत्राढ्यावुभयीं सिद्धिमापतुः। एवं जगन्मङ्गलमङ्गलात्मा मनुष्यभावात् परिगृह्य भक्तान् सञ्चारपूतां जगतीं विधाय ततानलीलाममलामघघ्नीम्। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते कर्मयोगे सिद्धनामधारकसंवादे दम्पती श्रीगुरुसंवादो नाम 17। अवधूतचिन्तन श्रीगुरुदेवदत्त।